वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वेषां सर्वासां च कृते स्वागतं सुस्वागतं च व्यहरामि। इदं त्रयोदशपत्रं पाठ्यग्रन्थः लघुशब्देन्दुशेखरः। लघुशब्देन्दुशेखरस्य कारकप्रकरणस्य आधारोऽधिकरणम् इति सूत्रम् आधृत्य विचारः क्रियते। एवं च अत्र सूत्रे पठितानि त्रीणि वार्तिकानि सन्ति। साधु असाधु प्रयोगे च निमित्तात् कर्मयोगे अक्तस्य इन विषयस्य कर्मणि उपसंख्यानम् एतेषां त्रयाणां वार्तिकानाम् अपि विचारः प्रचलति। पाठस्य मुख्यांशाः एवं भवन्ति। अधिकरण शब्दार्थः, अधिकरण विषयेपि कारकाणां क्रियान्वयित्व नियमः, आधारभेदः, गुणभूतापि क्रिया, कारक विभक्तौ प्रयोजिका, मासम् अधीति व्याकरण इत्यत्र मास शब्दस्य सप्तमी अभावः, साधु असाधु प्रयोगे च इति वार्तिकार्थः, निमित्तात् कर्मयोगे इति वार्तिकस्य प्रयोजनम्। आदौ आधारोऽधिकरणम् इति सूत्रम् आश्रित्य विचारः क्रियते। आदौ उपक्रमः। कौण्डभट्टस्य मते सप्तम्याः आश्रयो अर्थः यतः सप्तमी अधिकरणे च इति सूत्रेण अधिकरणे सप्तमी विधीयते। आधारोऽधिकरणम् इति सूत्रेण आधारस्य अधिकरण संज्ञा भवति। आध्रियते क्रिया अस्मिन् इति आधारः। आधार शब्दस्य यमेव व्युत्पत्तिः भवति। आध्रियते क्रिया अस्मिन् इति आधारः। कारकाधिकारात् क्रियायाः अपेक्षा भवेति। क्रियाधार इति आकांक्षा उदेति। तत्र कस्य आधारः इति आकांक्षायां साक्षात् क्रियाधारत्वं न संभवति। अतः कर्तृकर्म अन्यतर वृत्ति क्रियाधारत्वम् एव लभ्यते। साक्षात् फलाधारस्य अधिकरण संज्ञा न भवति। परया कर्म संज्ञया अधिकरण संज्ञायाः बाधो भवति। यतो हि अष्टाध्यायी क्रमे आदौ अधिकरण संज्ञा तदनन्तरं कर्म संज्ञा। यद्यपि कारकानां क्रमेण कर्तृकर्म करण संप्रदान अपादान अधिकरणम् इति अधिकरण संज्ञा अंतिमे वर्तते, परंतु अष्टाध्यायी सूत्र पाठे आदौ अधिकरण संज्ञा सूत्रम तदनन्तरं कर्म संज्ञा सूत्रम। अतएव कर्म संज्ञायाः परत्वात् कर्म संज्ञया अधिकरण संज्ञायाः बाधो भवति। साक्षात् व्यापाराश्रयस्य अधिकरण संज्ञापि भवितुं नार्हति। यतो हि व्यापाराश्रयः कर्ता भवति। एवं च कर्तृसंज्ञापि परा भवति। अतएव विप्रतिषेधे परं कार्यम् इति नियमेन परया कर्तृसंज्ञया अधिकरण संज्ञायाः बाधो जायते। अतः कौण्डभट्टेन उक्तं कारके इति अधिकृत्य विहित सप्तम्याः क्रियाश्रय इत्येव यद्यपि तात्पर्यं, तथापि अत्र कर्तृकर्म द्वारा तदाश्रयत्वम् अस्त्येव। नागेशस्य मते कर्तृकर्म द्वारक फल व्यापार आधारत्वम् अधिकरणत्वम्
कर्तृकर्म द्वारा फल व्यापारयोः यह आधारः तत्वम् अधिकरणत्वम् इति अर्थः। कर्तृकर्म घटित परंपरा संबंधेन कर्मनिष्ठ फलरूप क्रियाधारस्य कर्तृनिष्ठ व्यापार रूप क्रियाधारस्य च अनेन अधिकरण संज्ञा विधीयते। भर्तृहरिणापि उक्तम् कर्तृकर्म व्यवहिताम् असाक्षात् धारयत् क्रियाम् उपकुर्वत् क्रिया सिद्धौ शास्त्रे अधिकरणं स्मृतम्। अधुना सूत्रार्थः विवेच्यते। आधारोऽधिकरणम् इति संज्ञा सूत्रम्। अनेन सूत्रेण अधिकरण संज्ञा विधीयते। आधारः भवति संज्ञे, अधिकरण भवति संज्ञा। आधारः प्रथमान्तं पदम्, अधिकरणम् अपि प्रथमान्तं। द्विपदमिदं सूत्रम्। कारके इति अधिकारो वर्तते। प्रथमान्तेन विभक्ति विपरिणम्य कारकम् इति संजातम्। अतः कर्तृकर्म द्वारा तन्निष्ठ क्रियायाः आधारः कारकम् अधिकरण संज्ञः स्यात् इति सूत्रार्थः प्रतिपादितः दीक्षितेन सिद्धान्त कौमुद्याम्। क्रियाधारस्य अधिकरण संज्ञा भवति। धातोः अर्थद्वयम् अस्ति, फलं व्यापारश्च। अतएव कौण्डभट्टेन भूषणसारे उक्तम् अस्ति फल व्यापारयो धातुः आश्रयेतु तिङ्गस्मृताः। फले प्रधानं व्यापारः तिङ्गर्थस्तु विशेषणम् इति। अर्थात धातोः अर्थद्वयं वर्तते, फलं व्यापारश्च। अर्थात फलाधारस्य व्यापाराधारस्य च अधिकरण संज्ञा फलिता। परंतु व्यापाराश्रयतया व्यापाराधारस्य कर्तृसंज्ञा प्राप्ता। फलाश्रयतया फलाधारस्य कर्म संज्ञा प्राप्ता। परत्वात् कर्तृकर्म संज्ञाभ्याम् अधिकरण संज्ञायाः बाधो भवति। अतः कटे सेते, स्थल्यां पचति इत्यादयः प्रयोगाः न संभवन्ति। अतः कर्तृकर्म द्वारा तन्निष्ठ आधारस्य अधिकरण संज्ञा स्यात् इति दीक्षितेन उक्तम्। अत्र उद्देश्यस्य भेदात् परस्पर बाध्यबाधक भावो न वर्तते। अत्र निष्कर्षः विवेच्यते। कारकाधिकारियेन एतेन सूत्रेण क्रियान्वयी अधिकरण संज्ञा विधीयते। क्रिया च धात्वर्थः एव। साक्षात् आधारस्य पराभ्यां कर्तृकर्म संज्ञाभ्याम् आक्रान्तत्वात् सूत्रमिदं व्यर्थं सत् ज्ञापयति यत् परंपरया तदाश्रयस्य ग्रहणं बोधयति। परंपरात् च कर्तृकर्म द्वारा एव। प्राचीन वैयाकरणानां मते अधिकरणकारकस्य परंपरा संबंधेन साक्षात् क्रियायाम् अन्वयो भवति। परंतु नागेशमते अधिकरणस्य साक्षात् कर्तृकर्मणोः अन्वयः कर्तृकर्म द्वारा क्रियायाम् अन्वयः न तु साक्षात् क्रियायाम्। अतएव प्राचीन वैयाकरण नागेशयोः मध्ये अत्र मतभेदो दरीदृश्यते। भूतानि कालः पचति इति वाक्ये
कालस्य कथम न सप्तमी इति शंका आयाति। अर्थात क्रियाभेदाय कालः स्यात्। अत्र क्रिया कस्मिन् काले जाता इति आकांक्षा उदयात् क्रियायाः आधारः कालः इति सिद्ध्यति। इत्थं क्रियाधारस्य कालस्य अधिकरण संज्ञा प्राप्नोति। अतः भूतानि कालः पचति वाक्य घटकात् काल शब्दात् सप्तमी स्यात् इति शंका जायते। अत्र समाधानं क्रियते। यद्यपि कालः परिच्छेदकतया क्रियायाः साक्षात् आधारो भवति, तथापि आधारोधिकरणम् इति सूत्रे आधारपदे स्वरित्व प्रतिज्ञा बलात् प्रयोग रूप व्याख्यानात् च कर्तृकर्म द्वारा आधारार्थः स्वीकरणीयः। अतः कालस्य अधिकरण संज्ञा न भवति। तथा च काल शब्दात् सप्तमी न स्यात्। किंच कालस्य आधारत्वेपि तस्य कर्तृत्वमेव स्यात् इति निष्कर्षः। अधिकरण विषयेपि कारकाणां क्रियान्वयित्व नियमः। तत्र क्रियाजनकत्वं कारकत्वं क्रियान्वयित्वं कारकत्वम् इत्यस्मिन् विषये अस्माभिः इतः पूर्वं चर्चा कृता। कारकाणां क्रियान्वयित्वम् इति नियमो अपि अधिकरण विषये परंपरया एव भवति। यस्य यद्द्वारा कारकत्वं तस्य तद्द्वारा एव क्रियान्वयः। अतएव कर्तृकर्म द्वारा क्रियाधारस्य अधिकरण संज्ञा विधाने अधिकरण कारकस्यापि क्रियान्वयः कर्तृकर्म द्वारैव भवति। यथा कटे आस्ते चैत्रः, अत्र कटस्य चैत्रकर्तृन्वय द्वारक क्रियान्वयात् अधिकरण संज्ञा सिद्ध्यति। एवं च कटाधिकरण कारकस्यापि चैत्रान्वय द्वारक क्रियायाम् अन्वयो भवति। अतएव अक्षेषु सौण्डः इति विग्रहे अक्षसौण्डः इति समासो जायते। अक्षस्य सौण्डरूपे कर्तरि अन्वयः, सौण्डस्य चारुत्वादि क्रियायाम् अन्वय स्वीकारे सामर्थ्य उपपत्ति पूर्वकः समासः संभवति। प्राचीन वैयाकरणानां मते अक्षेषु सौण्डः इत्यत्र अक्ष पदार्थस्य सौण्ड पदार्थे अन्वयाभावात् असामर्थ्यात् समासो न प्राप्नोति। अतः सौण्ड पदार्थस्य आसक्त सौण्डे लक्षणां विधाय समासः उपपाद्यते। प्राचीन वैयाकरणानां मते लक्षणा स्वीकारे गौरवं भवति। सौण्डे आसक्ति क्रियायाः अन्तर्भावं स्वीकृत्य आसक्ति क्रियायाम् अक्षस्य अन्वयः कृतः प्राचीन वैयाकरणैः। अतः लक्षणा स्वीकारे गौरवात् कयटादीनां प्राचीनानां वैयाकरणानां मतं न युक्तं प्रतिभाति। मूले वृक्षः कपि संयोग इति वाक्ये सप्तम्याः साधुत्वं विविच्यते। मूले वृक्षः कपि संयोगी
इति वाक्ये क्रियापदं नास्ति। क्रियाधारस्य अधिकरणसंज्ञा विधीयते। अतः मूले इत्यत्र कथम अधिकरणसंज्ञा इति मनसि जिज्ञासा उदेति। वस्तुतः क्रिया अध्याहार पूर्वकस्य अधिकरणस्य कर्तृद्वारा क्रियायाम् अन्वयो भवति। अतः मूले वृक्षः कपि संयोगी इत्यत्र अस्ति क्रिया अध्याह्रियते। अस्ति क्रियायाः आधारभूतः भवति मूलः। एवं च मूलस्य अधिकरणसंज्ञा सिद्धा भवति। तेन सप्तमी विधानं संगतं स्यात्। अधुना आधारभेदः उपस्थाप्यते। मुख्य गौण भेदेन आधारः द्विविधः। तत्र सकल अवयव व्याप्तौ व्यापक आधारत्वं यथा तिलेषु तैलम् इति। इदमेव मुख्यम् अधिकरणम्। सुरितेन अधिकारः इति सूत्रे भाष्ये एतत् स्पष्टम्। गंगायां घोषः गंगायां गावः इति गौणाधारस्य उदाहरणम्। गंगा शब्दस्य गौणे तीरे अर्थे लक्षणा स्वीक्रियते। गौणाधारेपि सप्तमी विभक्तेः प्रयोगः भवति। अतएव गौणाधारोपि सप्तम्यादिशक्यः एव। आधारस्य त्रैविध्यम् अधुना विविच्यते। आधारः त्रिविधः। औपश्लेषिकः, वैषयिकः, अभिव्यापकश्च। औपश्लेषिकः नाम उपगतः श्लेषः उपश्लेषः नाम संयोगः इत्यर्थः। अत्र उप इति अविवक्षितम् अथवा उप समीपे श्लेषः संबंधः उपश्लेषः उपश्लेषात् आगतः औपश्लेषिकः। ततः आगतः इति अर्थे अध्यात्मादित्वात् ठञ् प्रत्ययः। किन्तु नागेशमते उप समीपे श्लेषः नाम संबंधः उपश्लेषः। उपश्लेषेण कृतः इति विग्रहे ठक् प्रत्यये औपश्लेषिक पदं निष्पद्यते। अतएव सामीप्य वृत्ति संबंधकृत आधारः औपश्लेषिक इति उच्यते। अतएव इको यणचि इति सूत्रे अचिपदे औपश्लेषिक आधारस्य सप्तमी विधानं युक्तं भवति। समीपवृत्ति क्रियाधार औपश्लेषिकः इति स्वीकारात् एव यन्मासे अतिक्रान्ते दीयते इत्यत्र मासस्य अधिकरणसंज्ञा सिद्ध्यति। औपश्लेषिकाधारस्य उदाहरणं भवति कटे अस्ते इति। उपश्लेषः संयोगः इति। पक्षं समाश्रित्य औपश्लेषिकस्य उदाहरणं प्रदत्तं सिद्धान्तकौमुद्याम्। आधार आधेययोः अत्र संयोग संबंधः। अत्र पक्षे वटे गावः सेरते गुरौ वसति इत्यादौ संयोगस्य अभावात् अधिकरण संज्ञा न स्यात् इति प्रश्नः आयाति। वस्तुतः गोयुक्त देश संयोगस्य संयोग रूपतया
तस्य बटादौ वर्तते, अतः न दोषः। समीपे श्लेषः इति पक्षेपि सामीप्यस्य संयुक्त संयोग रूपतया तद अवच्छेदेन संयोगस्य विद्यमानत्वात् गुरौ इत्यत्रापि अधिकरणत्वम् उपपद्यते। नागे समते तु कटे अस्ते इति औपश्लेषिकस्य उदाहरणं न युक्तम्, यतः संहितायां सूत्रे तत्र च दीयते इति सूत्रे भाष्ये समीपत्वार्थः स्वीकृतः, परन्तु कटे आस्ते इत्यत्र सामीप्याभावात् औपश्लेषिकम् अधिकरणं न संभवति इति नागेशस्य आशयः। जद्वा इति उक्त्वा अपरं समाधानं प्रदत्तं नागेशेन श्लेषस्य समीपम् उपश्लेषम् अर्थात् आरोपित श्लेषः उपश्लेषेण कृतम् औपश्लेषिकम् इति व्युत्पत्त्या एकदेशावच्छेदेन संबंधस्य अवयवेनि आरोपः स्यात्, अर्थात् एकदेशे क्रियायाः संबंधेपि क्रियायाः समीपवृत्तिता स्वीकृता। अतः कटे आस्ते इति वाक्ये कटपदे औपश्लेषिकाधिकारे सप्तमी विहिता। कटस्य एकदेशः मुख्याधारः, अवशिष्टः कटः गौणाधारः, एतत् सर्वं गौणम् अधिकरणम्। अतः औपश्लेषिकाधारः गौणाधारः इति कथ्यते। वैषयिकाधारस्य उदाहरणं मुख्ये इच्छा अस्ति, अर्थात् ज्ञानजन्या भवेत् इच्छा, इच्छाजन्या कृतेर्भवेत्। ज्ञानात् इच्छति ततो यतते तदुतरं फलप्राप्तिरिति क्रमः। सर्वा इच्छा अविषया एव, अतः इच्छायां मोक्षः विषयतया भासते, तस्मात् अधिकरणत्वेन मोक्ष शब्दात् सप्तमी सिद्धा भवति। अभिव्यापकाधारः व्याप्य व्यापक भाव घटित परंपरा संबंधेन क्रियाश्रयः अभिव्यापकः। सकल अवयव व्याप्तौ व्यापक आधारत्वम् अभिव्यापकत्वम् इति नागेशेन शेखरे प्रतिपादितम्। सर्व अवयवावच्छेदेन आधेय संबंधाश्रयः इति अर्थः। अभिव्यापकस्य उदाहरणं भवति तिलेषु तैलं सर्वस्मिन्नात्मा अस्ति। तिलेषु तैलम् इत्यत्र स्व अवयवेषु समवायेन तिलस्य सत्वात् तेषु सर्वत्र तैलस्य संयोगेन संभवात् अभिव्यापकत्वात् तत्र अधिकरणे सप्तमी भवति। तदनन्तरम् एकं वार्तिकम् अस्ति। अक्तस्य इन विषयस्य कर्मणि उपसंख्यानम्। अधुना एतत् वार्तिक विषये विचारः क्रियते। आदौ वार्तिकार्थः इन विषयो यस्य स इन विषयस्य इन इनन्तः विषय प्रकृतिः वर्तनभूमिः वा सप्तम्यधिकरणे इति सूत्रात् सप्तमी इति पदम् अनुवर्तते। यदि
अक्त प्रत्ययान्त शब्दः इन प्रत्ययस्यापि विषयो भवति तदा अक्तांत प्रकृति के न इनंतार्थ निरूपित अनुक्त कर्मणि सप्तमी विभक्ति भवति ते वार्तिकार्थ अक्तस्य इन विषयस्य कर्मणि उपसंख्यानम् इति वार्तिकस्य उदाहरणं भवति अधीति व्याकरणे अधि उपसर्गात् इंग अध्ययने इति धातुः भावे अक्त प्रत्यये अधितम इति रूपम निष्पन्नम ततः इष्टादिभ्यश्च इति सूत्रेण कर्तरि इन प्रत्यये अधितम अनेन इति विग्रहे अधीति इति रूपम निष्पन्नम भवति। यद्यपि इष्टादिभ्यश्च सूत्रे अनेन इति नोपदिष्टम तथापि श्राद्धम अनेन इति सूत्रात् अनेन पदस्य अनुवर्तनेन इष्टादिभ्यश्च इति सूत्रेण इन प्रत्ययो भवति। ततः कर्मणः विवक्षायां गुणभूत क्रियया अध्ययन क्रियया संबंध्यमानं व्याकरण पदम अनविहितं कर्म भवति। अतः अक्तस्य इन विषयस्य कर्मणि उपसंख्यानम् इति वार्तिकेन व्याकरण शब्दात् सप्तमी विधीयते। कर्तृकर्मणः कृते इति सूत्रेण षष्ठी विधीयते। एवं च अतः अनेन वार्तिकेन सप्तमी उपपद्यते। एवं च कृतपूर्विकटम इत्यत्र यथा कटपदे द्वितीया विहिता तथैव व्याकरणपदात् द्वितीया प्राप्ता ताम बाधित्वा अनेन वार्तिकेन व्याकरण शब्दे सप्तमी विहिता। गुणभूतापि क्रिया कारक विभक्तौ प्रयोजिका भवति। अतः भूषणसारे उक्तम् अविग्रहागतादिस्था ग्रामादिकर्मभिः क्रिया संबध्यते तद्वत् कृतपूर्व्यादिषु स्थिता। अर्थात न विविच्य ग्रहो यस्याः सा अविग्रह विशेषतया पृथक न अवभाषमाना अर्थात प्रकारतया भासमाना गुणीभूता वा सा गुणभूतापि क्रिया ग्रामं गतः इत्यत्र अक्तार्थ विशेषणीभूता गमधातुवाच्या क्रिया कर्म संज्ञायां प्रयोजिका भवति। एवं कृतपूर्विकटम इत्यत्रापि गुणभूता क्रुधात्वर्थ क्रिया कटस्य कर्मत्व प्रयोजिका। तथा च अधीति व्याकरण इत्यत्र इनर्थं प्रति गुणभूता अध्ययन क्रिया प्रयोज्या कर्म संज्ञा अत्र व्याकरण शब्दात् प्राप्यते। मासम् अधीति व्याकरण इत्यत्र मास शब्दात् सप्तमी न स्यात् इति शंका। यथा अधीति व्याकरण इत्यत्र अक्तस्य इन विषयस्य इति वार्तिकेन व्याकरण शब्दात् सप्तमी विधीयते तथैव मासम् अधीति व्याकरणे इत्यत्र मासकर्मणः अनेन वार्तिकेन कथं सप्तमी न भवति इति शंका उदेति। अत्र समाधानं क्रियते। लक्ष्यानुरोधी रूप व्याख्यानात् काल व्यतिरिक्त कर्मणि एव अक्तस्य इन विषयस्य इति वार्तिकेन सप्तमी विधीयते। अतएव
मासम अधीति व्याकरण इति प्रयोग घटकात् मासकर्मणः सप्तमी न भवति। तदनन्तरम् अपरं वार्तिकं वर्तते साध्वसाधु प्रयोगे च। अधुना तद्वार्तिकं विविच्यते। आदौ वार्तिकार्थः साध्नोतीति परकार्यम् इति साधुः तद्भिन्नः असाधुः। सप्तमी पदम् अनुवर्तते। साधु शब्दस्य असाधु शब्दस्य च योगे यं प्रति साधुता असाधुता च प्रदर्श्यते तत्र सप्तमी भवति इति वार्तिकार्थः। उदाहरणं यथा साधुः कृष्णो मातरि। साधु शब्दस्य योगे सप्तमी इत्यस्य उदाहरणमिदं श्रीकृष्णः मातरि साधुः। असाधु कृष्णो मातुले। असाधु शब्द योगे सप्तमी इत्यस्य उदाहरणं मातुः भ्राता यः कंसः तस्मिन् विषये असाधुः श्रीकृष्णः। दुष्ट कंस नाशकर्ता कृष्णः इत्यर्थः। अर्थात् श्रीकृष्णः मातरं प्रति साधुः मातुलं प्रति असाधु इत्यर्थः। अत्र मातृसंबंधी साधुता मातुल संबंधिनी असाधुता च अभिव्यज्यते। अतः शेषे षष्ठी इति षष्ठी प्राप्ता, परन्तु तां षष्ठीं बाधित्वा अनेन वार्तिकेन सप्तमी विधीयते। अत्र वार्तिके साधु शब्दोपदेशः व्यर्थः इति शंका याति। साधु निपुणाभ्याम् अर्चायाम् अप्रतेः इति सूत्रेण साधुः कृष्णः मातरि इत्यत्र सप्तमी विधानं संभवति। अतः वार्तिके अस्मिन् साधु शब्द उपदेशस्य आवश्यकता नास्ति इति शंका आगच्छति। अत्र समाधानं क्रियते। साधु निपुणाभ्याम् इति सूत्रेण अर्चा शब्देन अर्चा पूजा प्रशंसा विवक्षिता, परन्तु वार्तिके अस्मिन् तत्त्वकथनमात्रं विवक्षितम्। तत्त्वकथनमात्र गम्यमाने अर्थात् सज्जनमात्र गम्यमाने अनेन सूत्रेण साधु शब्द योगे सप्तमी न संभवति। अतः अस्मिन् वार्तिके साधु शब्द उपदेशः कृतः। निमित्तात् कर्मयोगे इति अपरं वार्तिकं स्वीकृतं सिद्धान्तकौमुद्यां तदालोच्यते। अधुना आदौ वार्तिकार्थः निमित्तवाचकात् सप्तमी विधीयते इति अर्थः। तस्य निमित्तस्य प्रत्यासत्या स्व अन्वयी क्रिया कर्मणा योगे इत्यर्थः। अत्र निमित्तं क्रियाफलम् एवंच फलं सप्तम्यर्थः। युजीर् योगे इति धातोः घञ् प्रत्यये योग शब्दः निष्पन्नः। योगः संबंधः। प्राचीन वैयाकरणानां मते योगः संयोगः समवायश्च। कर्मणः योगे निमित्तवाचकात् प्रातिपदिकात् सप्तमी स्यात् इति सूत्रात् वार्तिकार्थः। अस्य उदाहरणं चर्मणि दीपिनं हन्ति दन्तयोर्हन्ति कुञ्जरं केशेषु चमरिहन्ति सिम्नी पुष्कलको हतः। चर्मणः दीपिनं हन्ति। चर्मणः हेतोः दीपिनः हननम्। अतः हेतौ इति सूत्रेण अत्र तृतीया प्राप्ता, परन्तु
ताम तृतीयां बाधित्वा अनेन वार्तिकेन सप्तमी विधीयते। अतः हनन क्रियायाः फलं भवति कर्म। यद्यपि हनन क्रियायाः फलं भवति प्राणवियोगः, तथापि कर्म लाभ इच्छाधीनं हननं भवति। अतः हनन क्रियायाः फलं सिद्धम्। कर्म संबंधश्च स्वरूप सम्नेव निमित्तम्। दीपि चर्मणोः अंडकोश मृगयोः समवाय संबंधः, इतरयोः संयोग संबंधः। कुंजरः गजः, पुष्कलकः कस्तूरी प्रधानो मृगविशेषः। चर्मणि दन्तयोः केशेषु सिम्नि एतानि चत्वारि सप्तम्यन्तानि पदानि अस्य वार्तिकस्य उदाहरणानि सन्ति। दीपि कर्म हनन क्रियाफलं भवति कर्म प्राप्ति रूपम्। गजकर्मक हननस्य फलं दन्तद्वय प्राप्ति रूपम्। चमरी कर्मक हननस्य फलं केश प्राप्ति रूपम्। मृगकर्मक हननस्य फलं कस्तूरी लाभ रूपम्। मुक्ता फलाय करिणं घ्नन्ति इत्यत्र कथं सप्ति न स्यात् इति शंका आयाति। मुक्ता फलाय करिणं घ्नन्ति वीराः हे रघुवीरः इत्यत्र निमित्त रूप मुक्ता फलस्य करिणा साकं संयोग संबंधेन अन्वयो भवति। अतः निमित्तवाचकात् मुक्ता फल शब्दात् अनेन वर्तिकेन कथं सप्तमी न स्यात् इति शंका उदेति। अत्र समाधानं क्रियते। वस्तुतः मुक्ता फलानि आहर्तुं घ्नन्ति करिणम् इत्याकारिकां विवक्षां स्वीकृत्य क्रियार्थ उपपदस्य च कर्मणि स्थानिनः इति सूत्रेण मुक्ता फल शब्दात् चतुर्थी विभक्तिः विहिता। इत्थम् आधारोधिकरणम् इति सूत्रस्य व्याख्यानं सम्पन्नम्। एवं च अत्र सूत्रे पठितानि त्रीणि वार्तिकानि अपि चर्चितानि। अन्ते च पाठस्य सारांशः उपस्थाप्यते। आधारोधिकरणम् इति अधिकरण संज्ञा विधायकं सूत्रम्। क्रियाधारस्य अधिकरण संज्ञा भवति। प्राचाम्मते अधिकरणकारकस्य परंपरा संबंधेन साक्षात् क्रियायाम् अन्वयो भवति। नागेशमते अधिकरणस्य साक्षात् कर्तृकर्मणोः अन्वयः। फलाकालस्य आधारत्वेपि तस्य कर्तृत्वमेव स्यात्। अतः भूतानि कालः पचति इति वाक्ये काल शब्दात् न सप्तमी। आधारः त्रिविधः औपश्लेषिकः वैषयिकः अभिव्यापकश्च। सप्तम्यधिकरणे इति सूत्रेण अधिकरणकारकस्य सप्तमी विधीयते। अत्र सूत्रे त्रीणि वार्तिकानि स्वीकृतानि लिखितेन गुणभूतापि क्रिया कारक विभक्तौ प्रयोजिका निमित्तवाचकात् सप्तमी भवति इति सम्।